एव मम भर्ता इति अहं मनसा तं वृतवती इति सावित्री तयोः पुरतः वदति। एतद् वचनं श्रुत्वा नारदः वदति, अहो बत महत् पापं सावित्र्या नृपते कृतम् अजानन्त्या यदनया गुणवान् सत्यवान् वृतः। सः वदति, अहो बत महत् पापम्। अत्र बत इत्यस्य विशेषार्थः कोऽपि नास्ति। तत्र उद्वेगेन कश्चन उद्गारः कृतः, अहो बत। तत्र भगवद्गीतायामपि एषः एव प्रयोगः, तत्र अहो बत महत् पापं कर्तुं व्यवसिता वयम् इति अर्जुनः प्रायः प्रथमाध्याये अस्ति। तत्रापि एवमेव अहो बत महत् पापम् इति प्रायः व्यासेन एतद् वाक्यं तत्र तत्र प्रयुज्यते इति मन्ये। अन्यत्र अहं न श्रुतवान्, कदाचित् स्यात्, पश्यामः। भवत्या महत् पापकार्यं कृतं। सावित्र्या हे नृपते, भवत्या इति साक्षात् सः नारदः सावित्रीम् उद्दिश्य न कथयति, अपि तु अश्वपतिम् उद्दिश्य वदति, हे नृपते सावित्र्या महत् पापं कृतं। कथम्? अजानन्त्या यदनया गुणवान् सत्यवान् वृतः। एतया अजानन्त्या अनया यं वस्तुस्थितिं न जानाति वस्तुतः। सत्यवतः विषये, सत्यवतः इत्युक्ते सत्यवान् इत्यस्य, तत्र सत्यवान् इत्यत्र सत्यवत् शब्दः तकारान्तशब्दः अस्ति। तस्य नाम सत्यवान् इति यदस्ति तत् प्रथमान्तम्, किन्तु तत्र प्रातिपदिकं वक्तव्यं चेत् सत्यवत् इति प्रातिपदिकं भवति। तथा च सत्यवान् सत्यवन्तौ सत्यवन्तः इत्येवं रूपाणि, अतः तस्य रूपाण्येव तत्र प्रयुज्यन्ते। यत्र यत्र कुत्रापि तस्य विषये यदा उच्यते तदानीं सत्यवतः, सत्यवते, सत्यवन्तं, सत्यवता, सत्यवती इत्येवं रीत्या तस्य सत्यवतः विषये यदा यदा उच्यते तदानीम् एवं विभक्तिरूपाणां प्रयोगः क्रियते। तथा च क्षम्यता महोदय, एक्चुअली दशश्लोक पूर्वमेव आरम्भं कुर्वन्तु। 94 अध्यायः श्लोकात् आरम्भं करणीयम्। कुत्र? मार्कण्डेय उवाच अथ मध्राधिपो राजा नारदेन समागतः। Jayashree, we finished the 10 shlokas from this chapter, no? Last class. 41. We finished until where she comes back and says... Okay. Got it. Shamita. स्पष्ट जातं खलु? We are fine, Dhanamurti. Okay. Maybe I missed it. Continue. एवञ्च तत्र अनया सावित्र्या अजानन्त्या इत्युक्ते कञ्चन विषयम् अजानती एषा सत्यवन्तं वृतवती, किन्तु सः सत्यवान् गुणवान् अपि अस्ति। सः सत्यवान् गुणवान् अस्ति। अत्र सत्यवान् इति विशेषणरूपेण न, अपि तु तस्य नाम एव सत्यवान् इति। अत्र पुनः पुनः यदा प्रयोगः क्रियते तदा तस्य यं युवकं एषा वृतवती तस्य युवकस्य नाम सत्यवान् इति। एवञ्च सः सत्यवान् इति यः युवकः एतया वृतः सः गुणवान् अस्ति, किन्तु तस्य विषये कञ्चन विषयं एषा न जानाति इति कारणेन तं वृतवती, इत्युक्ते तम् इष्टवती। कः विषयः? सत्यं वदत्यस्य पिता सत्यं माता प्रभाषते तथास्य ब्राह्मणाश्चक्रुः नामैतत् सत्यवान् इति। सत्यं वदत्यस्य पिता,
तस्य युवकस्य नाम सत्यवान् इति कथं तस्य नाम आगतम् इति चेत् तस्य पिता सत्यं वदति, तस्य मातापि सत्यमेव प्रभाषते, तथा अस्य ब्राह्मणाः चक्रुः नाम एतत् सत्यवान् इति। एतेन कारणेन तस्य सत्यवान् इति नाम ब्राह्मणाः कृतवन्तः, चक्रुः कृतवन्तः। चक्रुः इति शब्दः अस्माकं परिचितः एव, वयं पूर्वं दृष्टवन्तः। चकार चक्रतुः चक्रुः इति कृ धातोः लिट्लकारे प्रथमपुरुषरूपाणि। करोति इति यत् क्रियापदमस्ति तत्र तस्य लिट्लकारे चकार चक्रतुः चक्रुः इति कृतवन्तः इत्यर्थः। तथा च एतस्य नाम सत्यवान् इति ऋषयः कृतवन्तः। बालस्याश्वाः बालस्याश्वाः प्रियाश्चास्य करोत्यश्वाश्च मृन्मयान् चित्रेऽपि विलिखत्। यत्र श्वा इत्येव खलु, किमस्ति? अश्वः इत्येव खलु? श्वा एव, श्वा। अस्तु अस्तु अस्तु। चित्रेऽपि विलिखत्यश्वांश्चित्राश्व इति चोच्यते। एतस्य बालकस्य चित्राश्वः इत्यपि नाम अस्ति इति वदति सः। किमर्थं, कुतः तत् नाम आगतम् इति चेत् बालस्य अश्वाः प्रियाः, तस्य बालस्य, बालः इत्युक्ते तस्य युवकस्य, बालः इति नारदः वदन् अस्ति, अस्तु तस्य युवकस्य अश्वाः प्रियाः, सः अश्वान् बहु इच्छति। करोत्यश्वांश्च मृन्मयान्, मृन्मयान् अश्वान् सः करोति, मृत्तिकाद्वारा सः अश्वस्य निर्माणं करोति, अश्वस्य मूर्तिं निर्माति मृत्तिकया। चित्रेऽपि विलिखत्यश्वान्, चित्रेऽपि अश्वमेव विलिखति इत्युक्ते अश्वस्य एव चित्रं करोति सः, अश्वस्य एव चित्रं निर्माति। तेन कारणेन तस्य चित्राश्वः इति अपि नाम आगतम्। अतः सः चित्राश्वः इत्यपि उच्यते, सः बालकः, सः युवकः चित्राश्वः इत्यपि उच्यते। तदा राजा वदति, अपि इदानीं स तेजस्वी बुद्धिमान् वा नृपात्मजः, क्षमावानपि वा शूरः सत्यवान् पितृवत्सलः। अपि इदानीं स तेजस्वी बुद्धिमान् वा नृपात्मजः, क्षमावान् अपि वा शूरः सत्यवान् पितृवत्सलः। सः तेजस्वी, राजा पृच्छति, यदा नारदः एतं विषयं वदति तदा राजा पृच्छति, अपि इदानीं सः तेजस्वी बुद्धिमान् वा नृपात्मजः, क्षमावान् अपि वा शूरः सत्यवान् पितृवत्सलः इत्युक्ते तस्य युवकस्य विषये एतान् प्रश्नान् तस्मिन् युवके एते गुणाः सन्ति खलु इति राजा नारदं पृच्छति। अपि सः तेजस्वी इत्युक्ते सः तेजस्वी एव खलु इति। अपि सः बुद्धिमान्, सः बुद्धिमान् एव खलु। अपि सः क्षमावान्, सः नृपात्मजः यः अस्ति, अपि सः नृपात्मजः क्षमावान्, अपि सः शूरः, अपि सः सत्यवान्, अपि सः पितृवत्सलः। तत्र अपि इति शब्दः प्रश्नवाचकः। वयं किम् इति शब्दस्य प्रयोगं कुर्मः खलु, किं सः तेजस्वी, किं सः बुद्धिमान् इत्येवं किम् इत्यस्य प्रयोगः यथा क्रियते, यस्मिन् अर्थे क्रियते तस्मिन्नेव अर्थे अत्र अपि इति शब्दस्य प्रयोगः कृतः। अतः अत्र प्रश्नक्रमः एवमस्ति। इति एते गुणाः तस्मिन् सन्ति खलु, एतैः गुणैः युक्तः एव खलु सः इति राजा पृच्छति। यतोहि पिता सर्वदापि तस्मिन् वरे विद्यमानान् गुणान् पश्यति। कन्या वरयते रूपम् इति अस्ति खलु श्लोकः, तं श्लोकं पूर्णं न स्मरामि। तत्र
कन्या किं पश्यति, रूपं पश्यति, किन्तु पिता तत्र तस्मिन् गुणाः सन्ति वा इति पश्यति। तदेव सः पृच्छन् अस्ति इदानीं। तदा नारदः वदति, विवस्वानिव तेजस्वी बृहस्पतिसमो मतौ महेन्द्र इव वीरश्च वसुधेव समन्वितः। सः तेजस्वी वा इति पृष्टवान् खलु। सत्यं, सः तेजस्वी। कथमिव? विवस्वानिव तेजस्वी। सः सामान्यरूपेण तेजस्वी इति न, विवस्वान् इव तेजस्वी। विवस्वान् नाम सूर्यः। सूर्यः यथा तेजस्वी तथैव एषोऽपि तेजस्वी अस्ति। तेजसि सः सूर्येण समः अस्ति, विवस्वता समः अस्ति। बृहस्पतिसमो मतौ। मतिः इत्युक्ते बुद्धिः। सः बुद्धिमान् वा इति पृष्टवान् खलु। बुद्धौ सः बृहस्पतिसमः। तथैव महेन्द्र इव वीरश्च। सः शूरो वा इति पूर्वं पृष्टवान् आसीत्। सत्यं, सः शूरः, सः वीरः। कथमिव? महेन्द्रः इव। महेन्द्रः शिवः, शिवः इव सः वीरः। वसुधेव समन्वितः। वसुधा इव। तत्र क्षमावान् इति पृच्छति खलु। क्षमावान् वा इति पूर्वस्मिन् श्लोके यः प्रश्नः आसीत् तस्य उत्तररूपेण इदानीं कथयति। वसुधा इव समन्वितः। समन्वितः इत्युक्ते क्षमागुणेन समन्वितः, क्षमागुणेन युक्तः इत्युक्ते वसुधा यथा क्षमवती तथा एषोऽपि क्षमावान् इत्युक्ते क्षमागुणे एषः वसुधया समानः अस्ति। एवञ्च तेजसि सूर्येण समः, बुद्धिमत्तायां बृहस्पतिना समः, शौर्ये महेन्द्रेण समः, तथैव क्षमागुणे वसुधया समः। अतः एते सर्वेपि गुणाः तस्मिन् सन्ति इति वदति। तदा अश्वपतिः पृच्छति, अपि राजात्मजो दाता ब्रह्मण्यश्चापि सत्यवान् रूपवानप्युदारो वाप्यथवा प्रियदर्शनः। अपि राजात्मजः दाता। राजात्मजः इत्युक्ते राजकुमारः, आत्मजः इत्युक्ते पुत्रः, इत्युक्ते सः राजपुत्रः सत्यवान् यः अस्ति। अपि सः दाता। दाता इत्युक्ते यः ददाति सः दाता, इत्युक्ते यः दानं करोति सः दाता। सः दानशीलो वा इत्युक्ते सः दानशीलः एव खलु इति। अपि सः दाता ब्रह्मण्यश्चापि सत्यवान्। ब्रह्मण्यः। ब्रह्मण्यः इति शब्दस्य अत्र ब्राह्मणभक्तः इति अर्थः दत्तः व्याख्याने। सः ब्राह्मणभक्तः खलु, ब्राह्मणान् सः आदरेण पश्यति खलु। अपि सः सत्यवान्, सः सत्यवादी एव अस्ति खलु। अपि सः रूपवान्, अपि सः उदारः। रूपवान् इत्युक्ते सुन्दरः। अपि सः उदारः। उदारः इत्युक्ते आङ्ग्लभाषायां जनरस् इति वदन्ति खलु, तथा उदारत्वं तस्मिन् अस्ति वा? सः क्रूरः नास्ति खलु, उदारः एव खलु। रूपवानप्युदारो वाप्यथवा प्रियदर्शनः। सः प्रियदर्शनः एव खलु। प्रियदर्शनः इत्युक्ते गुड् लुकिङ्ग् इति यदुच्यते तादृशः, इत्युक्ते द्रष्टुं सः सुन्दरः खलु इति। तदा नारदः वदति, साङ्कृतेरन्ति देवस्य स्वशक्त्या दानतः समः ब्रह्मण्यः सत्यवादी च शिबिरौषीनरो यथा। अत्रापि इदानीं सः दृष्टान्तं वदति। दाने सः रन्तिदेवेन समः। तत्र सङ्कृतिः
इति कश्चित् आसीत्, तस्य पुत्रः रन्तिदेवः। अत्र सांकृतः इति, सांकृते रन्तिदेवस्य स्वशक्त्या दानतः समः। तत्र संकृति इति कश्चन प्रायः तत्र संकृतः इति कश्चित् स्यात्, तस्य पुत्रः सांकृतिः, तस्य सांकृतेः। तत्र सांकृतेः इत्यत्र विसर्गः यः आसीत् सः विसर्गः अत्र लुप्तः इत्येवम् अस्माभिः स्वीकरणीयं भवति। अत्र हिन्दी व्याख्याने संकृतिनन्दनः इति तथा उक्तमस्ति। इत्युक्ते संकृतिः इति कश्चित् अथवा काचिदपि भवितुमर्हति, किन्तु अत्र सांकृतिः इति इकारान्तशब्दः अस्ति, अतः एव सांकृतेः इति षष्ठीविभक्तौ प्रयोगः एवं कृतः। तर्हि सांकृतिः इति रन्तिदेवस्य विषये वक्तव्यं चेत् कदाचित् संकृतः इति तस्य पितुः नाम स्यात्। किमपि भवतु, तस्य पितुः नाम किम् इति अत्र स्पष्टतया न ज्ञायते, किन्तु तस्य पुत्रः इति कारणेन सांकृतिः इति एतस्य नाम आगतम्। अत्र विद्यमानं पदं सांकृतिपदं, तस्य षष्ठीविभक्तौ एकवचने सांकृतेः सांकृतेः इति। तत्र विद्यमानस्य विसर्गस्य लोपः जातः, अग्रे रेफः अस्ति इति कारणेन, अतः सांकृते रन्तिदेवस्य इत्येवं जातम्। एवञ्च रन्तिदेवः दानगुणे अतीव प्रसिद्धः। तस्य कथापि अस्ति, रन्तिदेवस्य दानगुणविषये कथापि अस्ति। अतः दाने सः रन्तिदेवेन समः। कीदृशं दानं? स्वशक्त्या दानं। रन्तिदेवः यथाशक्ति दानं कृतवान्, यथाशक्ति इत्यपेक्षया यावच्छक्ति दानं कृतवान्। इत्युक्ते तस्य यावत् दानं कर्तुं सः शक्नोति तावत् कृतवान् सः। इत्युक्ते सम्पूर्णां शक्तिं तत्र विनियुज्य सः दानं कृतवान् आसीत्। तेन कारणेन स्वशक्त्या दानविषये रन्तिदेवेन समः अस्ति अयं सत्यवान्। तथैव ब्रह्मण्यः, यथा भवता पृष्टं सः ब्राह्मणभक्तो वा इति पृष्टं खलु, सत्यं सः ब्रह्मण्यः एव, ब्राह्मणभक्तः एव। सत्यवादी च, कथं सत्यवादी? शिविरौशीनरो यथा, औशीनरः शिविः यथा सत्यवादी आसीत् तथा एषोऽपि सत्यवादी। शिविः इति कश्चित् चक्रवर्ती उशीनरस्य राजा आसीत्। उशीनरः इत्युक्ते इदानीं भारतस्य पञ्जाब् यदस्ति, पञ्जाब् प्रान्तः यः अस्ति सः एव तत्र पूर्वम् उशीनरः इति उच्यते स्म। तस्य राजा इति कारणेन औशीनरः इति अपि शिवेः अपरं नाम, अतः औशीनरः शिविः। एवञ्च औशीनरः शिविः यथा सत्यवादी आसीत्, इत्युक्ते तां कथामपि वयं जानीमः। तत्र यदा कश्चन कपोतः तथैव कश्चन श्येनः इत्येतौ द्वौ आगतौ, तत्र कपोतः प्राणरक्षणार्थम् आगत्य शिविं प्रार्थितवान्, किन्तु तत्र श्येनः तम् आगत्य शिविम् आगत्य पृष्टवान्, एषः मम आहारः, अतः एषः भवता मह्यं दातव्यः इति। तदा शिविः वदति, नैव, तत्र शरणागतः भूत्वा आगतः अस्ति एषः कपोतः, तस्मात् एतस्य रक्षणं मया कर्तव्यं, भवते एतं न दास्यामि इति राजा वदति, शिविः वदति। नैव,
अयं तु अधर्मः अस्ति, यतोहि भवान् एतं मह्यं न ददाति चेत् मम आहारः एव न भवति अद्य। तेन कारणेन मम आहारस्यापि व्यवस्था भवता करणीया इति कारणेन एषः कपोतः दातव्यः एव इति। नैव अन्यत् किमपि पृच्छतु इति वदति। तदा भवतः शरीरस्य मांसमेव ददाति चेत् चिन्ता नास्ति, एतं कपोतम् अहं त्यजामि इति वदति श्येनः। अस्तु इति तस्य शरीरस्यैव मांसं सः ददाति, किन्तु सः वदति एतस्य कपोतस्य यावान् भारः तावद्भारयुक्तं मांसं भवतः शरीरस्य मांसं भवान् यदि ददाति तर्हि अहम् एतं कपोतं त्यजामि इति। अस्तु इति तत्र तुलायाम् एकत्र कपोतं स्थापयित्वा अपरत्र स्वशरीरस्य मांसमेव तत्र स्थापयति अपरस्मिन् पार्श्वे। किन्तु यावदपि सः स्थापयति तस्य कपोतस्य भारेण समः न भवति तस्य मांसस्य भारः। अन्ततो गत्वा सः स्वयमेव तत्र उपविशति। तदा सः वदति, भवतः परीक्षार्थमेव आवाम् आगतवन्तौ, तत्र द्वयोर्मध्ये एकः प्रायः सः कपोतः अग्निः, श्येनः इन्द्रः इत्येवं प्रायः, अथवा विपरीततया एवं तौ आगतवन्तौ इत्येवं तत्र कथा अस्ति। अतः शिबिः वचनं दत्त्वा तस्य परिपालने प्रसिद्धः इति कारणेन सत्ये अथवा सत्यवादित्वे अयं सत्यवान् अपि शिबिना समः अस्ति इति नारदः वदति। तथा अग्रे वदति, ययातिरिवचोदारः, ययातिः इव उदारः च। ययातिः उदारः आसीत्, ईदृशी तस्य उदारता, तस्य ययातेः अपि कथा काचित् भिन्ना कथा भवति। सोमवत् प्रियदर्शनः, अत्र इदानीम् एकैकस्यापि एवं कथा भवति। रन्तिदेवस्य कथा अस्ति, शिवेः कथा इदानीं मया उक्ता, ययातेः कथा अस्ति, सोमस्य कथा अस्ति, एवम् अग्रे येन येन समः इति वदति तेषां सर्वेषामपि एतत् सम्बद्धा काचित् पूर्वकथा अस्ति। इदानीं तत्सर्वं वयं न पश्यामः इत्युक्ते एतदपि कारणं तां सर्वां कथाम् अहं न जानामि इत्यपि अत्र कारणम्। अतः ययातिः इव सः उदारः, सोमवत् प्रियदर्शनः, सोमः यथा प्रियदर्शनः द्रष्टुं सुन्दरः तद्वद् एषोऽपि। रूपेण अन्यतमः अश्विभ्याम्, रूपेण अश्विभ्याम् अन्यतमः, तत्र अश्विनौ द्वौ स्तः वस्तुतः, किन्तु ताभ्यां सह एषोऽपि तत्र युक्तः भवति। इत्युक्ते तैः सह तिष्ठति चेत् अत्र कौ अश्विनौ कः सत्यवान् इति न ज्ञायते। तथा यथा तौ सुन्दरौ तथैव एषोऽपि सुन्दरः, रूपेण ताभ्यां समः एषः इति तात्पर्यम्। द्युमत्सेनसुतो बली, तादृशः द्युमत्सेनसुतः सः, द्युमत्सेनः इति तस्य पितुः नाम, द्युमत्सेनसुतः सः बली अपि अस्ति। अनन्तरं सदान्तः समृदुः शूरः ससत्यसंयतेन्द्रियः समैत्रस्थो नसूयश्च सह्रीमान् द्युतिमांश्च सः। सदान्तः समृदुः शूरः ससत्यसंयतेन्द्रियः समैत्रस्थो नसूयश्च सह्रीमान् द्युतिमांश्च सः। वस्तुतः अश्वपतिना ये प्रश्नाः पृष्टाः तेषां सर्वेषाम् उत्तरं नारदेन दत्तं। तेन सह इतोपि तस्मिन् केचन गुणाः सन्ति इति वदति। सः दान्तः,
दान्तः इत्युक्ते दमनशीलः इति। कस्य दमः? दमः इत्युक्ते इन्द्रियनिग्रहः इति उच्यते। अतः सः दान्तः इत्युक्ते सः इन्द्रियनिग्रहवान्, इन्द्रियनिग्रही अस्ति सः। सः मृदुः, सः उदारो वा न वा इति पूर्वं पृष्टमासीत् खलु। उदारः इति उक्तं तेन, इदानीं पुनः वदति सः मृदुः। शूरः सः, सः सत्यः। सत्यः इत्युक्ते सत्यवादी इति, सत्यभाषी। संयतेन्द्रियः, इन्द्रियाणां संयमः तस्य अस्ति। संयतम् इन्द्रियम् अथवा संयतानि इन्द्रियाणि येन सः संयतेन्द्रियः इत्युक्ते इन्द्रियाणां विषये तस्य संयमः अस्ति। सः मैत्रः, मैत्रः इत्युक्ते मैत्रीवान् इत्यर्थः। इत्युक्ते सर्वैः सह यस्य मैत्री अस्ति तादृशः मैत्रः। स्नेहशीलः इत्यर्थः। तादृशः स्नेहशीलः अस्ति सः। अनसूयश्च, असूयागुणः, असूयागुणः इति न वक्तव्यम्, असूया इति सः स्वभावः तस्य नास्ति। अतः अनसूयः, न विद्यते असूया यस्य सः अनसूयः इति। अतः सः असूयारहितः अस्ति, अनसूयः अस्ति। तथैव सः ह्रीमान्, ह्रीः इत्युक्ते लज्जा इत्यर्थः। तत्र अनसूयः इत्यत्र असूयारहितः इत्यस्ति खलु। असूया इति शब्दस्य अर्थः कः इति तत्र उच्यते। असूया इति शब्दस्य गुणेषु दोषाविष्करणम् इति अर्थः। इत्युक्ते अन्यस्मिन् गुणाः सन्ति चेदपि तत्र दोषस्य अन्वेषणं यदि कश्चित् करोति तर्हि तस्य विषये तस्य असूया अस्ति इति अर्थः। इत्युक्ते गुणेषु दोषस्य अन्वेषणं यत् क्रियते सः स्वभावः एव असूया इति उच्यते। एतस्य तादृशः स्वभावः नासीत् इति। अनन्तरं सः ह्रीमान्, ह्रीः इत्युक्ते लज्जा, लज्जावान् आसीत्। द्युतिमान्, द्युतिः इत्युक्ते कान्तिः, प्रकाशः, शोभा। अतः तस्य द्युतिः अपि आसीत् इति कारणेन सः द्युतिमान् इत्येवम् एते सर्वे गुणाः तस्मिन् आसन्। अनन्तरं नित्यशश्चार्जवं तस्मिन् स्थितिस्तस्यैव च ध्रुवा संक्षेपतस्तपो वृद्धैः शीलवृद्धैश्च कथ्यते। एकक्षणं तत्र अनुवादे कः अर्थः दत्तः इति पश्यन्नस्मि। एतस्य एतादृशाः गुणाः सन्ति इति के वदन्ति इति अत्र नारदः वदति। इदानीं सत्यवान् तस्य मातापितृभ्यां सह तत्र वने वासं कुर्वन् अस्ति। तत्र ऋष्याश्रमाः भवन्ति। तत्र विद्यमानाः ये ऋषयः सन्ति तपोवृद्धाः, शीलवृद्धाश्च, इत्युक्ते तपसा वृद्धाः इत्युक्ते महत् तपः आचरितवन्तः। तथैव शीलवृद्धाः, शीलवन्तः, शीलेन वृद्धाः अथवा शीलैः वृद्धाः, तपसा वृद्धाः ये सन्ति ते यद् वदन्ति तद् इदानीं संक्षेपतः मया उच्यते, अथवा ते संक्षेपतः एवं वदन्ति इति वा तस्य अर्थः स्वीकर्तुं शक्यते। इत्युक्ते तस्य विषये, तस्य गुणानां विषये संक्षेपेण एवं जनाः वदन्ति। के वदन्ति? तपसा वृद्धाः, शीलेन च वृद्धाः इत्युक्ते तादृशाः तपस्विनः तथा वदन्ति। किं वदन्ति? नित्यशश्च आर्जवं तस्मिन्
स्थितिः तस्यैव च ध्रुवा। आर्जवम् इत्युक्ते सरलता इत्यर्थः अत्र दत्तः। ऋजुत्वम् इत्यर्थः आर्जवम् इत्युक्ते। ऋजुः इत्युक्ते वस्तुतः स्ट्रेट् फॉर्वर्ड इति सोऽपि अर्थः अस्ति। इत्युक्ते तस्य स्वभावे वक्रता नास्ति, ऋजुत्वम् अस्ति तस्य स्वभावे इति कारणेन सः आर्जवम् इत्युक्ते ऋजुत्वम् इत्येव अर्थः। ऋजुः इति यः शब्दः अस्ति तस्य ऋजोः भावः ऋजुत्वम् इति यथा भवति तथैव आर्जवम् इत्यपि भवति। अतः आर्जवम् इति शब्दस्य ऋजुत्वम् इत्यर्थः अत्र सरलता इत्यर्थः दत्तः अस्ति अनुवादे। एवञ्च सर्वदापि तस्मिन् आर्जवम् इत्येषः गुणः भवति। तथैव ये सद्गुणाः उक्ताः इदानीं तस्मिन् एते सद्गुणाः सन्ति इति इदानीं एतावत्पर्यन्तम् उक्तं, तेषु सर्वेषु सद्गुणेषु तस्य सर्वदापि स्थितिः भवति। कदाचिदेव ते सद्गुणाः दृश्यन्ते तस्मिन् इति न, सर्वदापि ते गुणाः तस्मिन् दृश्यन्ते। अतः सर्वदापि एषः एतैः सद्गुणैः युक्तः भवति, एतान् सद्गुणान् प्रकटीकरोति इति नारदः अश्वपतिं वदति। तदा अश्वपतिः पृच्छति। अश्वपतिरुवाच गुणैरुपेतं सर्वैस्तं भगवन् प्रब्रवीषि मे दोषानप्यस्य मे ब्रूहि यदि सन्तीह केचन। तं सर्वैः गुणैः उपेतं मे प्रब्रवीषि। इदानीं भवान् मां तस्य विषये वदन् अस्ति। किं वदन् अस्ति? सः सर्वैः गुणैः उपेतः इति भवान् वदन् अस्ति। सर्वैः गुणैः उपेतं तं मां वदति भवान्। त्वं मां वदसि अथवा त्वं मां प्रब्रवीषि वदसि। अतः इदानीं सर्वे गुणाः ज्ञाताः। तर्हि दोषानप्यस्य मे ब्रूहि यदि सन्तीह केचन। यदि तत्र केचन दोषाः सन्ति तर्हि तानपि वदतु। एतावत्पर्यन्तं भवता गुणाः उक्ताः, इदानीं तत्र दोषाः यदि सन्ति, इदानीं भवतः कथनं यदि शृणुमः तर्हि एवं प्रतीयते यत् तत्र तस्मिन् कोऽपि दोषः एव नास्ति इति। अतः यदि तस्मिन् कोऽपि दोषः अस्ति अथवा केऽपि दोषाः सन्ति तर्हि तान् दोषान् अपि ब्रूहि। ब्रूहि इत्युक्ते वद। अत्र उभयत्रापि ब्रून् धातोः प्रयोगः कृतः। ब्रूहि इत्येतत् लोट् लकारे भवति। ब्रवीतु ब्रूतां ब्रुवन्तु ब्रूहि ब्रूतं ब्रूत इति। ब्रूहि इति मध्यमपुरुषे एकवचने भवति लोट् लकारे। तदा नारदः वदति एक एवास्य दोषो हि गुणान् आक्रम्य तिष्ठति स च दोषः प्रयत्नेन न शक्यमतिवर्तितुम्। एतावद्भिः सद्गुणैः युक्तस्य एतस्य एकः एव दोषः, एक एवास्य दोषः। कः? किन्तु सः एकः दोषः यः कोऽपि भवतु, सः एकः दोषः सर्वान् गुणान् आक्रम्य तिष्ठति। इदानीम् एतावन्तः सद्गुणाः सन्ति चेदपि तस्मिन् विद्यमानः यः एकः दोषः इदानीं मया उच्यते, सः तु एतान् सर्वान् गुणान् आक्रम्य तिष्ठति। इत्युक्ते तत्र सर्वेपि गुणाः निरस्ताः भवन्ति। इत्युक्ते तस्मिन् विद्यमानाः सर्वेपि गुणाः निष्प्रयोजकाः भवन्ति। तथा तस्य एकः दोषः अस्ति। स च दोषः प्रयत्नेन न शक्यम् अतिवर्तितुम्। केनापि प्रयत्नेन तस्य दोषस्य अतिवर्तनम् इत्युक्ते तस्य दोषस्य निवारणं कर्तुं न शक्यते। तं दोषम् अतिवर्तितुं नैव शक्यम्। इत्युक्ते तस्मात् दोषात् मुक्तिं प्राप्तुम् अथवा तस्य दोषस्य निवारणं कर्तुं नैव शक्यते, प्रयत्नेनापि न शक्यते इति वदति। एको दोषोऽस्ति नान्योऽस्य सोऽद्य प्रभृति सत्यवान् संवत्सरेण क्षीणायुः देहन्यासं करिष्यति।
एकः दोषः अस्ति न अन्यः अस्य एक एव तस्य दोषः कः सः सः अद्य प्रभृति संवत्सरेण क्षीणायुः संवत्सरेण क्षीणायुः इत्युक्ते तस्य आयुषः क्षयार्थम् इतोपि एकः संवत्सरः एव अवशिष्टः अस्ति इति सः संवत्सरेण क्षीणायुः इत्युक्ते तस्य आयुः इदानीं समाप्तप्रायमस्ति तस्य आयुषः सम्पूर्णतया क्षयनिमित्तम् इतोपि एकः एव वर्षः एकः एव संवत्सरः अपेक्षितः एकमेव वर्षम् अपेक्षितम् एकेन वर्षेण सः गतायुः भवति इत्युक्ते तस्य आयुः समाप्यते इत्युक्ते इतः परम् एकं वर्षमेव सः जीवति संवत्सरेण क्षीणायुः देहन्यासं करिष्यति मरणं प्राप्नोति इति न वदति देहन्यासं करिष्यति न्यासः इत्युक्ते स्थापनम् इत्यर्थः अधः स्थापनम् इत्युक्ते किं तत्र देहत्यागं करोति इति तर्हि सः एकं वर्षम् एव इतः परं जीवति तदा राजा वदति ये हि सावित्रि गच्छस्व अन्यं वरय शोभने इदानीं राज्ञः उद्विग्नता सञ्जाता टेन्शन् सञ्जातं तस्य राज्ञः अश्वपतेः ये हि सावित्रि गच्छस्व ये हि गच्छस्व इति सर्वाणि क्रियापदानि विरुद्धार्थकक्रियापदानि सर्वाणि इति सः वदति अन्यं वरय शोभने ते शोभने अन्यं वरय मास्तु भवती तमहम् इच्छामि इति वदति खलु मास्तु तं विहाय अन्यं कमपि वरय अन्यं कमपि पश्यतु अन्येन केनचित् सह विवाहं करोतु तस्य दोषो महानेको गुणान् आक्रम्य च स्थितः किमर्थम् इत्युक्ते तस्य एकः दोषः चेदपि सः महान् अस्ति तस्य दोषः एकः महान् सः किं करोति गुणान् आक्रम्य तिष्ठति सर्वानपि गुणान् आक्रम्य तिष्ठति इत्युक्ते सर्वानपि गुणान् सप्रेस् कृत्वा सर्वानपि गुणान् निरस्य सर्वानपि गुणान् निष्प्रयोजकान् कृत्वा सः एकः दोषः तिष्ठति तेन कारणेन तं विहाय अन्यं कमपि पश्यतु इति वदति यथा मे भगवान् आह नारदो देवसत्कृतः संवत्सरेण सोऽल्पायुः देहन्यासं करिष्यति यथा इदानीं नारदेन उक्तं संवत्सरेण सः अल्पायुः इत्युक्ते तस्य आयुषः क्षयार्थम् इतोपि एकः एव संवत्सरः अवशिष्टः अतः संवत्सरेण सः अल्पायुः देहन्यासं करिष्यति इति यथा मे भगवानाः नारदो देवसत्कृतः देवसत्कृतः नारदः देवसत्कृतः इति अत्र नारदस्य विशेषणं देवैः अपि सत्कृतः नारदः नारदस्तु देवर्षिः अस्ति तेन कारणेन देवाः अपि तम् आद्रियन्ते देवाः अपि तं पूजयन्ति देवाः अपि तं सत्कुर्वन्ति अतः देवैः सत्कृतः सः नारदः भगवान् माम् इदमेव आह इदमेव उक्तवान् सकृदंशो निपतति सकृत्कन्या प्रदीयते सकृदाः ददानीति त्रीण्येतानि सकृत् इति सावित्री वदति इदानीं सावित्री अपि बुद्धिमती अस्ति सा वदति सकृत् अंशः निपतति अंशः इत्युक्ते तत्र प्रापर्टी इत्युक्ते भूमिः अथवा या कापि सम्पत् पैतृकं यत्किञ्चिदस्ति धनम् अथवा पैतृकसम्पत् या अस्ति तस्याः सम्पदः भागः यः भवति इत्युक्ते दायादेषु अथवा भ्रातृषु यः भागः भवति सः भागः एव अंशः इति उच्यते अंशः सकृत् निपतति इत्युक्ते तत्र सम्पदः भागः भ्रातॄणां मध्ये एकवारमेव क्रियते पुनः पुनः तत्र परिवर्तनं न क्रियते इति अर्थः अस्य सकृत् अंशः निपतति सकृत् कन्या प्रदीयते कन्या एकवारमेव प्रदीयते एकस्मै दत्वा पुनः
स्वीकृत्य अन्यस्मै तु न प्रदीयते। एकवारम् एकस्मै कन्या दत्ता चेत् सा दत्ता इत्येव। अतः सकृत् एव कन्या प्रदीयते। सकृत् इत्युक्ते एकवारम् इत्यर्थः। सकृत् द्विः त्रिः चतुः पञ्चवारम् अथवा पञ्चकृत्वः षट्कृत्वः षड्वारम् इत्येवं रीत्या तत्र एते शब्दाः भवन्ति। सकृत् इति शब्दस्य एकवारम् इत्यर्थः। एवञ्च सकृत् एव कन्या प्रदीयते। सकृत् आह ददानीति यस्मै कस्मैचित् अहम् एतत् भवते ददामि इति यदि उच्यते तर्हि एकवारं यदुक्तं तत् तदेव तिष्ठति। पुनः तत्र परिवर्तनं न क्रियते। न क्रियते इत्युक्ते न कर्तव्यम् इति। परिवर्तनं तत्र न कर्तव्यम्। कश्चित् दानशीलः स्वस्य वाक्ये परिवर्तनं न करोति। एकवारम् इदमहं ददामि ददामि इति तत्र लोट्लकारे उत्तमपुरुषे एकवचनं। करवाणि पठानि गच्छानि इत्येवं तथैव ददामि एवञ्च यत्किञ्चित् एतत् अहं भवते ददामि इति यदि वचनं दत्तं तर्हि तद् एकवारं यत् वचनं दत्तं तदेव पालनीयं। तदेव अन्तिमं। तदेव तिष्ठति। अतः त्रीणि एतानि सकृत् एतानि त्रीणि एकैकवारमेव क्रियते। अतः दीर्घायुरथवाल्पायुः सगुणो निर्गुणोऽपि वा सकृत् वृतो मया भर्ता न द्वितीयं वृणोम्यहम्। अतः यं युवकम् अहं वृतवती सः दीर्घायुर्वा भवतु अल्पायुर्वा भवतु, सगुणो वा निर्गुणो वा भवतु, सः सगुणो वा भवतु निर्गुणो वा भवतु, गुणैः युक्तः भवतु अथवा गुणैः रहितः भवतु, चिन्ता नास्ति। तस्य आयुः दीर्घं भवतु अथवा तस्य आयुः अल्पं भवतु, चिन्ता नास्ति। सकृत् वृतः मया भर्ता, सः भर्तृरूपेण सः मम भर्ता इति मया एकवारं सः वृतः, सः मया भर्ता इति अङ्गीकृतः, मया इष्टः सः। अतः न द्वितीयं वृणोम्यहम्। द्वितीयं कमपि अहं न वृणोमि, द्वितीयं कमपि अहं न परिणेष्यामि, न इच्छामि, न अङ्गीकरोमि इति। मनसा निश्चयं कृत्वा ततो वाचाभिधीयते, क्रियते कर्मणा पश्चात् प्रमाणं मे मनस्ततः। आदौ मनसि निश्चयः क्रियते। मनसा निश्चयं कृत्वा आदौ यत्किमपि करणीयं चेत् आदौ मनसि निश्चयः क्रियते, ततः वाचा अभिधीयते। सम्यक् मनसि निश्चयं कृत्वा एव वचनेन तत् उच्यते। इत्युक्ते तत्र वाचा शब्दरूपेण तदुच्यते। इत्युक्ते एवं करिष्यामि इति। ततः परं क्रियते कर्मणा पश्चात्, क्रियते कर्मणा पश्चात्, ततः परं क्रियाद्वारा तस्य साक्षात् अनुष्ठानमेव। अतः यदा अस्माभिः किमपि उच्यते तदा ततः पूर्वम् अस्माभिः सम्यक् विचिन्त्य निश्चयः क्रियते मनसा। ततः परम् उच्यते, ततः परं साक्षात् तत् क्रियते। प्रमाणं मे मनस्ततः, ततः मम मनः प्रमाणम्। इत्युक्ते मनसि अहं सङ्कल्पं कृतवती एतदेव अत्र प्रमाणम्। एकवारं मनसि अहं सङ्कल्पं यदि कृतवती तर्हि तदेव कर्तव्यम् इति सा तत्र वदति। तदा नारदः वदति, स्थिरा बुद्धिर्नरश्रेष्ठ सावित्र्या दुहितुस्तव
नैषा वारयितुं शक्या धर्मादस्मात् कथञ्चन। सः वदति, हे नरश्रेष्ठा, सावित्र्याः बुद्धिः स्थिरा अस्ति। स्थिरा बुद्धिः नरश्रेष्ठा, सावित्र्याः दुहितुस्तव। तव दुहितुः सावित्र्याः बुद्धिः स्थिरा अस्ति। नैषा वारयितुं शक्या अस्मात् धर्मात्। अस्मात् धर्मात् एषा वारयितुं नैव शक्या। कथञ्चन, केनापि प्रकारेण एषा अस्मात् धर्मात् वारयितुं न शक्या। नान्यस्मिन् पुरुषे सन्ति ये सत्यवति वै गुणाः, प्रधानमेव तस्मान्मे रोचते दुहितुस्तव। नारदोऽपि इदानीम् अनुमोदनं करोति, समर्थनं करोति। अन्यस्मिन् पुरुषे न सन्ति एते गुणाः, नान्यस्मिन् पुरुषे सन्ति ये सत्यवति वै गुणाः। सत्यवति, सत्यवान् इत्यस्य सप्तम्यां एकवचनं। सत्यवति, तस्मिन् युवके ये गुणाः सन्ति ते अन्यस्मिन् पुरुषे न सन्ति। अतः प्रधानमेव तस्मान्मे रोचते दुहितुस्तव। तस्मात् कारणात् तव दुहितुः तस्मै प्रधानमेव मे रोचते, मह्यं रोचते। तस्मै विवाहं कृत्वा तस्मै भवान् ददातु, तदेव समीचीनम् इति ममापि भाति इति नारदः वदति। राजोवाच, अविचाल्यं तदुक्तं यत् तथ्यं भगवता वचः, करिष्याम्येतदेवञ्च गुरुर्हि भगवान् मम। अविचाल्यं तदुक्तं यत् तथ्यं भगवता वचः। भगवता नारदेन यद् वचः उक्तं, यद् तथ्यम् उक्तं, तत् अविचाल्यं। तत्र किमपि परिवर्तनं न भवति। अविचाल्यम् इत्युक्ते तत् विचालयितुं न शक्यते, इत्युक्ते तत् परिवर्तयितुं न शक्यते इत्यर्थः। अतः करिष्याम्येतदेवञ्च, एतत् एवञ्च अहं करिष्यामि इत्युक्ते एतत् एवम् इत्युक्ते एवम् इत्युक्ते एवं भवता उक्तरीत्या अहं करिष्यामि। गुरुर्हि भगवान् मम, भवान् मम गुरुः। भगवान् इत्युक्ते भवान् मम गुरुः इति। नारदः तदा वदति, अविघ्नमस्तु सावित्र्याः प्रदाने दुहितुस्तव, साधयिष्याम्यहं तावत् सर्वेषां भद्रमस्तु वः। नारदः तत्र सर्वेषाम् आशीर्वादं कृत्वा गच्छति। अविघ्नमस्तु सावित्र्याः, सावित्र्याः अविघ्नमस्तु, तस्याः सर्वे विघ्नाः अपगच्छन्तु, निवारिताः भवन्तु। प्रदाने दुहितुस्तव, तव दुहितुः सावित्र्याः प्रदाने अविघ्नमस्तु इति एवम् अन्वयः स्वीकरणीयः। तव दुहितुः सावित्र्याः, दुहितुः इति षष्ठी विभक्तिः, तव दुहितुः सावित्र्याः प्रदाने अविघ्नमस्तु। तव पुत्र्याः सावित्र्याः विवाहे येऽपि विघ्नाः मा सन्तु, अहं साधयिष्यामि। अहं साधयिष्यामि इत्युक्ते अहम् इतः निर्गच्छामि इदानीम् इति। साधयिष्याम्यहं तावत् सर्वेषां भद्रमस्तु वः। वः सर्वेषां, युष्माकं सर्वेषां, वः इत्युक्ते युष्माकं सर्वेषां भद्रमस्तु, शुभम् अस्तु इति उक्त्वा सः गच्छति। अत्र दुहितुः इति तत्र गतकक्षायां भगिन्या कयाचित् पृष्टं खलु, तत्र दुहिता इत्यत्र दुहधातुः अस्ति वा इति। तत्र सिद्धान्तकौमुद्याः व्याख्याने प्रायः बालमनोरमायाम् इति स्मरामि, तत्र मया दृष्टं, तत्र दुहधातुः एव तत्र उक्तः, या दोग्धि सा दुहिता इति। किन्तु तत्र प्रत्ययः कः इति न स्मरामि, कश्चन उणादिप्रत्ययः अस्ति, किन्तु धातुः दुहधातुः एव। अतः या दोग्धि सा दुहिता इति तत्र एतत् निर्वचनं तत्र कृतमासीत्।
किं दोग्धि इत्यादिकं तत् यत्किमपि स्वीकर्तुं शक्यते तत्र, यतोहि अत्र सर्वत्रापि क्लेशः अयमेव। एवं यदि तत्र व्युत्पत्तिः उच्यते तर्हि तत्र कथञ्चिदपि अन्वयः कर्तुं शक्यते। किं दोग्धि इत्युक्ते यत्किमपि वयं तस्य उत्तररूपेण वक्तुं शक्नुमः, किन्तु आहत्य दुहधातुः एव तत्रापि दर्शितः। अस्तु, एवञ्च एवं सर्वेषाम् आशीर्वादं कृत्वा सः नारदः ततः निर्गच्छति। अस्तु, अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु। अद्य एतावत्पर्यन्तं वयम् अत्र समापयामः। प्रश्नाः सन्ति चेत् पृच्छन्तु। Yeah, any questions? Vijaya. Yes, Vijaya. नमस्ते महोदय, विजया अस्मि। नमस्ते नमस्ते नमस्ते। मम द्वित्राः प्रश्नाः सन्ति। अस्तु। तत्र आह इति ब्रू धातुः लट् लकारे, परन्तु साधारणतया मया दृष्टं सर्वत्र भूतकालार्थे एव अर्थः दत्तः भवति। किमर्थं तत् इति प्रश्नः। आह इति शब्दस्य विषये अहं एकवारं सम्यक् अवलोकनं कृत्वा अहम् अग्रिमकक्षायामेव वदामि। स्मरामि अहम् एतत् स्मृत्वा अहम्, अथवा कदाचित् तन्मध्ये कदाचित् अहं दृष्ट्वा श्रीवाणी भगिन्यै अपि ददामि, कदाचित् सा तत्र गणेपि स्थापयितुं शक्नोति, किन्तु अहम् एकवारं परिशील्य वदामि। अनन्तरं तत्र ब्रह्मण्यः इति अस्ति एकं पदम्। आमां, तत्तु यत् प्रत्ययः वा, यथा तव्यतनि? यत् सत्यं, यत् प्रत्ययः। अस्तु अस्तु। अनन्तरं एहि इति इण् धातुः इति चिन्तयामि। आ उपसर्गः वा? सत्यं सत्यम्। आम् इति उपसर्गः, इण् गतौ धातुः, तस्य लोट्लकारे मध्यमपुरुषे एकवचनम्। एकवचने अस्ति। आमाम्। अनन्तरं पञ्चकृत्वः इति उक्तवान् भवान्। तत्र द्विः त्रिः अनन्तरं चतुर्वारम् इत्युक्ते किं पदं? चतुः इति भवति। अस्तु अस्तु। सकृत् इति एकवारम् इत्यर्थे, द्विः इति द्विवारम् इत्यर्थे। अत्र द्विः इति अव्ययं तत्। एवमेव त्रिः इति अव्ययम्, त्रिवारम् इत्यर्थः। तथैव चतुर्वारम् इत्यर्थे चतुः इति। ततः परं सर्वाभिः संख्याभिः सह, इत्युक्ते सर्वैः संख्यावाचकशब्दैः सह कृत्वः इति योजनीयं। पञ्चकृत्वः, षट्कृत्वः इति एतान्यपि अव्ययान्येव। तत्र कृत्वः इति यत्र यत्र भवति तत्र सर्वत्र तानि पदानि अव्ययानि भवन्ति। अहं पञ्चकृत्वः एतत् पुस्तकं पठितवान्, अथवा पञ्चकृत्वः पारायणं कृतवान्। अहं दिने 3 आहारसेवनं करोमि। अहं 10 कृत्वः, अथवा अहं 50 कृत्वः अथवा 100 कृत्वः जपं करोमि इत्येवं प्रयोगाः। एकः अन्तिमप्रश्नः। तथ्यम् इत्यपि यत् प्रत्यये एव महोदय? तथ्यम् इति तथ्यम् इत्यत्र एकस्मिन् श्लोके यत् प्रत्ययः न स्यात्, तत्र कश्चन अन्यः प्रत्ययः स्यात्, तत् गुणादिप्रत्ययो तु भवितुमर्हति। अस्तु। कदाचित् तत् इति शब्देन सह कश्चन प्रत्ययः योजितः इति मन्ये। अहं तदपि दृष्ट्वा वदिष्यामि। तर्हि मया किं द्रष्टव्यम्? एकं तथ्यम्, अपरम् आह इति। एतद्वयम् अहं वदिष्यामि अग्रिमकक्षायाम् अथवा ततः पूर्वम्। धन्यवादः महोदय। Anyone else? Questions?
मम तु समयः अस्ति, अतः मम चिन्ता नास्ति, भवतां समयानुगुणं कुर्वन्तः यावदपि प्रश्नान् प्रष्टुं शक्नुवन्ति। This is Ram here. I have some very basic questions only. Namaste. We missed you in the last class. Oh, okay. Thank you. No, but my question, Sarala questions all. I mean, question has Sarala. Okay, nothing. See, just 1 second. 26. Shadvimshati sloka. Sakrit Kanya Pradiyate. I couldn't understand. You explained, but I didn't understand. What does it mean? Especially the usage of Sakrit repeatedly is coming there. And Pradiyate means what? So that particular sloka is a little bit. तत्र सकृत् इति शब्दस्य एकवारं ओन्ली वन्स् इत्यर्थः। सकृत् इति शब्दस्य वन्स् इत्यर्थः। इत्युक्ते कन्यायाः दानम् एकवारमेव क्रियते। इत्युक्ते एकवारं कस्मैचित् कन्या दत्ता चेत्। Okay. Once if her marriage is conducted, then it is done only once. Correct. What is pradiyate there? What is pradiyate? Pradiyate इत्युक्ते दीयते इत्येव। Given. Okay. Okay. He is given only once. Okay. Got it. Okay. ददाति इति क्रियापदमस्ति, तत्र दीयते इति कर्मणि प्र इति उपसर्गः प्रदीयते इति। Okay. And Shatuvimshati sloka, Udirnam you said meaning as tension, is it? Chaturvimshati. Udirnaha, you said as tension, is it? Meaning? Satyam. उद्विग्नः इति शब्दः अत्र श्लोके नास्ति, किन्तु अहं तस्य यत् कारणम् उक्तवान्, किमर्थं सः एहि सावित्री गच्छस्व इति वदति खलु, तत्र तस्य सः उद्विग्नः आसीत्। उद्विग्नः इति तत्र शब्दः टेन्शन् इत्यस्मिन् अर्थे। And what is duhidustavaha? I think towards that is Trimshat sloka. 32 श्लोकः खलु। तत्र दुहितुः इत्युक्ते तव दुहितुः इति। तव दुहितुः इति तत्र वाक्यं, किन्तु तत्र दुहितुः तव इति कृतं, दुहितुस्तव इति सन्धिः कृतः। तव दुहितुः इत्युक्ते तव पुत्र्याः इति। दुहितुः इति तत्र षष्ठीविभक्तौ एकवचनं। दुहितृशब्दः दुहिता दुहितरौ दुहितरः, तस्य षष्ठीविभक्तौ एकवचने दुहितुः इति। तव दुहितुः प्रदाने इति एवं। तव पुत्र्याः प्रदाने इत्यर्थः। Okay, got it. Pradane. Last question. Saptadasha sloka. Sankrite is means similar, is it? That's the way you used it. No. Sankriti तत्र ग्रन्थिदेवस्य विशेषणरूपेण उक्तमस्ति सांकृतिः इति। इत्युक्ते तत्र सांकृतिः इति शब्दं पश्यामः चेत् ज्ञायते तत्र अपत्यार्थे कश्चन तथितप्रत्ययः तत्र योजितः इति। इत्युक्ते संकृतः अथवा संकृतिः इति कश्चित् पुरुषः, तस्य पुत्रः इत्यस्मिन् अर्थे सांकृतिः इति कथितान्तं रूपं भवति। तस्य इत्यर्थे सांकृतेः इति। सांकृतिः रन्तिदेवः, तस्य रन्तिदेवस्य, सांकृतेः रन्तिदेवस्य इति। अतः अत्र सांकृतिः इति अत्र श्लोके उक्तः शब्दः। Sorry, I didn't understand that. Okay, Sankrita is a person and his son is Sankritihi. Okay. Sorry, that was a little bit of. I got it. We are adding a tadita pratyaya with the word Sankrita, and after adding that pratyaya it becomes Sankriti. Sankriti, sorry. It becomes Sankriti.
Okay. Like Thank you. Dasharathihi. The popular example is Dasharathihi. Dasharathiya putrah Dasharathihi. Okay. That is what, okay, I got it. Ah. Yeah, got it. Dasharathim, I got it. Yeah. Thanks. Yeah. Okay, Kannan. Kannan Mahodaya वा? अस्तु. Namaste. Namaste. Your voice is very low, Kannan. Is it audible now? Little better. Yes, I can hear. Okay. This last class, Gata Kakshayam, ekasmin padam, Vimrshya. Tat pada artham. Vimrshya इत्युक्ते तत्र विमर्शं कृत्वा, विमर्शः इत्युक्ते कन्सल्टेशन्, कन्सल्ट् कृत्वा इत्यर्थः. विमृशति इति तत्र क्रियापदं. तत्र विमर्शति लट्लकारे विमृशति इति भवति. विमृश्य इति व्यवन्तं रूपम्. इत्युक्ते चिन्तनं कृत्वा, चर्चां कृत्वा इति. चर्चा. विचारं कृत्वा इति. Then abhidhiyate, the padartham. Abhidhiyam is अभिधीयते इत्युक्ते उच्यते इति. तत्र अभिधत्ते इति क्रियापदम्. अभिधत्ते. तत्र प्रसिद्धं क्रियापदं दधाति, ददाति न दधाति इति यदस्ति तस्य रूपद्वयं. तत्र परस्मैपदिरूपं दधाति इति, आत्मनेपदिरूपं धत्ते इति. तत्र अभि उपसर्गं योजयामः चेत् वदति इत्यर्थः भवति. अभिददाति. तत्र महापुराणः अस्ति इति कारणेन उच्चारणेऽपि अभिदधाति अथवा अभिधत्ते इत्येवं लट्लकारे रूपं भवति. तस्य कर्मणि रूपम् अभिधीयते. प्रत्यभिधानं. सत्यं. कथनम् इत्यर्थः. प्रत्यभिधानम् इत्युक्ते प्रतिकथनम् इति. यत्किमपि कश्चित् वदति तस्य रिप्लै इति प्रत्यभिधानम् इति. Then the duh dhatu for duhitaha. Duhita. You said ya dogdhi sa duhita. Is it right? Did I get it? Satyam. Dogdhi is to be born. Dogdhi ityukte na dogdhi iti shabdasya vastutah milking the cow is called dohanam. But here we cannot take that kriya. अतः एव मया उक्तं तत्र या दोग्धी सा दुहिता इत्येवं तत्र अस्ति चेदपि दुग्धम् is from dogdhi. सत्यम्. इत्युक्ते गोः दोहनं करोति. एवं रीत्या प्रयोगः भवति वस्तुतः. Last one is Vivaswan. So what is the Vivaswan इत्युक्ते सूर्यः. Surya. तत्र विवस्वत् इति तकारान्तशब्दः. तकारान्तं प्रातिपदिकमस्ति. विवस्वान्, विवस्वन्तौ, विवस्वन्तः इति रूपाणि तथा भवन्ति. Okay, धन्यवादः महोदय. Okay, anyone else? Okay, that is it, Mahodaya. तर्हि शान्तिमन्त्रेण समापयामः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्तिः. शुभरात्रिः सर्वेभ्यः. अग्रिमकक्षायां पुनः मिलामः. शुभरात्रि महोदय.
उपकरोति